ओम शिवाय नमः शंभवाय नमो नमः। ओम शिवाय नमः शंभवाय नमो नमः। अथ रुद्राष्टाध्यायी प्रथमोऽध्यायः। हरिः ओम गणानात्वा गणपतिगुं हवामहे ज्ञानात्वा गणपतिगुं हवामहे निधिनात्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधम् गायत्रे तिष्ठो जगत्यनुष्टुं पङ्क्त्या सह बृहतुष्णिनः ककुसूचिभिः संयन्तु त्वा द्वितरा या चतुष्पदा स्त्रीपदा या षट्पदः विछन्दा या सछन्दः सूचिभिः संयन्तु त्वा सस्तु मासा छन्दस आवृतः सह प्रमार्षयः सप्तदेव्याः पूर्वेषां पन्थामनुदृश्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् यज्जाग्रतो दूरमुदेति देवं तदुसुप्तस्य तथैवेति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि पशो मनीषिणो यो गृण्वन्ति विदधेषु धीरः यदपूर्वं यक्ष्मन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत् प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान् धृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतं मृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् च साम यजुर्विंशे यस्मिन् प्रतिष्ठिता रथनाभा विवारः यस्मिन् चितं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुसारथि स्वा निवयनमनुष्यान्ये नियते अभिशुभिर्वाजिन इव प्रत्यप्रतिष्ठं यदजिरं जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु। अथ द्वितीयोऽध्यायः। हरि ओम शास्त्रशीर्षः पुरुषः ससाक्ष सहस्रपात् स भूमिं सर्वतस्पत्वात्यतिष्ठ दशाङ्गुलं पुरुष अवेदं सर्वं यत् भूतं यच भाव्यम् उत्वामृतस्य शेषानो यदन्नेनातिरोहित एतावानस्य महिमातो जयांश्च पुरुषः पादो अस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदेत पुरुषः पादोऽस्ये भवत् पुनः ततो वेक्वं व्यक्रमत्शासनासनसने अभि ततो विराड जायत विराजो अधिपुरुषः स जातो अत्यरित्यश्च पश्चात् भूमिमथो पुरः तस्माद् ज्ञात सर्वहुतः संवृतं प्रसदाज्यं पशुस्तां चक्रे वायव्या नारण्या ग्रामाश्च ये तस्माद् ज्ञात सर्वहुतः ऋचः सामा निजगिरे छन्दांगं सिजगिरे तस्मादजायत तस्मादस्वा अजायन्ते ये केचोभयादतः गावूहजगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋखश्च यश्च ये यत पुरुषं व्यददु कतिधा व्यकल्पयन् मुखं किं मस्यासीत् किं बाहु किं रूपादा उच्यते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः क्रतः उरुत तदस्य द्वेष्यः पदभ्यः शूद्रो अजायत चन्द्रमा मनसो जातक्षसो सूर्यो अजायत श्रोताद्वायुश्च प्राणश्च मुखादग्निरजायत
नाभ्या आसीदन्तरिक्षं वंशिश्लोद्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोता तथा लोका अकल्पयन् यत पुरुषेण हविखा देवा यज्ञमत्वन्वत वसन्तो स्यासीदाज्यं ग्रीष्मा एद्मा शरद्भिः सप्ताशासन परिधयस्त्री सप्तसमितः कृत्वा देवा यज्ञं तन्वाना अवन्दन् पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि पृथिव्यानासनः ते हनातं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अदभ्यः संभृतः पत्वेरसाश्च विश्वकर्मण्य समवर्तताग्रे तस्य त्वष्टा वेदध्रूपमेति तन्मृतस्य देवत्वमाजान्मग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णतमस परस्तात् त्वमेव विदित्वाति मृत्युमेति नान्यः पन्था विद्यते नाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्मिन्नः तस्थुर्भुवनानि विश्वा यो दिवेभ्यः आतपतियो देवानां पुरोहितः पूर्वं यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तो देवा अग्रे तद्ब्रुवं यस्त्वेवं ब्राह्मणो विद्या तस्य देवा अस्वन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे सर्वे नक्षत्राणि रूपमश्विनो व्ययातम् ईखन्निखाणां मम ईखान् सर्वलोकं मयीखाणः। ओम शिवाय नमः, शंभवाय नमः, महेश्वराय नमो नमः।